ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितप्रकरणे अपि तत्र अपत्याधिकारप्रकरणे वयं भवामः। अस्य प्रकरणस्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। अधुना तस्मिन् पाठे अस्माभिः किं किं पठितं तद् एकवारम् आदौ स्मरामः। तस्मिन् पाठे अस्माभिः तस्यापत्यम् इति सूत्रं पठितं। तस्य च अर्थः दृष्टः। षष्ठ्यन्तात् कृतसन्धेः समर्थात् अपत्ये अर्थे उक्ताः वक्ष्यमाणाश्च प्रत्ययाः विकल्पेन भवन्ति इति अर्थः दृष्टः। एकम् उदाहरणमपि साधितम्। उपगोः अपत्यम् औपगवः इति। अपि च तत्र सिद्धान्तपराः ये विचाराः, नाम कथं कथम् अयं सूत्रार्थः अस्माकं सविधे लब्धः, तत्र अस्माभिः विमर्शः कृतः। विशेषः तत्र नाम घकालतनेषु कालनाम्नः इति ज्ञापकबलेन सुबन्तादेव तद्धितोत्पत्तिः भवति इति अस्माभिः तत्र दृष्टम्। अपि च विशिष्टा काचित् तद्धितस्य प्रक्रिया, नाम तत्र लौकिकविग्रहः अलौकिकविग्रहः सुब्लुक् इत्यादि सर्वं तत्र यथा अस्माभिः समासे अपि आचरितं तद्वत् अत्रापि तद् अनुष्ठीयते इति तत्र अस्माभिः दृष्टम्। ततश्च तत्र सूत्रार्थः कथं लब्धः इत्यत्र विचारः कृतः एव। उभयविधसामर्थ्यस्यापि अत्र चर्चा कृता। तदनन्तरम् औपगवः इत्यस्मिन् प्रयोगे विशेषेण तत्र वृद्धिविचारः कृतः। तत्र मूले उक्तम् आदिवृद्धिः अन्त्योपदः वृद्धिः बाधते इति। एवं किल, नाम उपगुशब्दात् वयम् अण् इति प्रत्ययं कुर्मः। तस्य उपगु इत्यत्र विद्यमानस्य उकारस्य स्थाने ओ इति अस्माभिः विधानं क्रियते, नाम ओर्गुणः इत्यनेन। तदनन्तरम् अवादेशः क्रियते। तर्हि तत्र उपगु अण् इत्यवस्थायामेव अन्त्यवृद्धिः भवति प्राप्यमाणा, नाम ऊ स्थाने औ इति। तथा चेत् इष्टं रूपं न लभ्यते, अनिष्टं रूपमेव लभ्यते, औपगावः इति। अपि च अत उपधायाः इत्यनेन सूत्रेण तत्र उपधावृद्धिः अपि प्राप्यमाणा भवति यदि वयम् आदौ गुणं कुर्मः, गुणात् परं तत्र वयम् अवादेशं वा कुर्मः। अतः तदपि तत्र न युज्यते। तथा कुर्मः यदि, तर्हि अपि तत्र अयं नाम औपगावः इत्येव तत्र अनिष्टः प्रयोगः भवति। सः अनिष्टः प्रयोगः यथा न स्यात् तदर्थं तत्र कश्चन सिद्धान्तः उच्यते यत् आदिवृद्धिः अन्त्योपदः वृद्धिः बाधते इति। परन्तु तत्र व्याख्यात्रा काचित् जिज्ञासा अपि उपस्थापिता वर्तते। का? नाम उभयोः अपि देशभेदः वर्तते। उभयोः नाम कयोः? नाम एकन्तु नाम आदिवृद्धिः या वर्तते तस्याः अन्त्यवृद्धिः च या वर्तते। अन्त्यवृद्धिः का? अचोण्यणिति इति। अपि च का? उपधः वृद्धिश्च या वर्तते। एतयोः नाम कयोः? आदिवृद्धेः अन्त्यवृद्धेः च, अथवा आदिवृद्धेः उपधावृद्धेश्च देशभेदः वर्तते। देशभेदः नाम स्थानभेदः वर्तते। नाम एकस्मिन्नेव स्थाने उभाभ्यां कार्यं न क्रियमाणं वर्तते। अतः उभयोः तत्र देशभेदकारणात् बाध्यबाधकभावः कथम्? एवं खलु? बाध्यबाधकभावश्च यदि न, तर्हि प्रकृते कथं वा बाधः
स्यात् आदिवृद्ध्या अन्त्यवृद्धेः अथवा उपधावृद्धेः। अतः एतादृशजिज्ञासायां जातायां तत्र उच्यते नाम अस्माभिः अग्रिमे पाठे इदानीं तस्याः जिज्ञासायाः समाधानम् इदानीं पठनीयं वर्तते। एतावान् विशेषः अस्माभिः कश्चन गतपाठे पठितः। अस्तु, इदानीं वयं या जिज्ञासा व्याख्यात्रा उपस्थापिता अथवा यः पक्षः उपस्थापितः तं पक्षं पुरस्कृत्य वयम् इदानीम् अग्रिमे पाठे इदानीं प्रविशामः। तत्र इदानीम् एषः सप्तमः पाठः अपत्याधिकारप्रकरणस्य आरब्धः भवति। समीचीनम्। आम्, गतपाठे अन्तिमा पङ्क्तिः अस्माभिः व्याख्यायाः एषा पठिता आसीत्। अचोण्यणिति इति अन्तवृद्धिम् अतोपधायाः इत्युपधावृद्धिं च आदिवृद्धिर्बाधते इत्यर्थः इति। इदानीम् अस्माभिः अग्रे तत्समाधानं प्राप्तव्यं वर्तते। नाम देशभेदे सत्यपि, नाम देशभेदे सति तुल्यबलविरोधः न भवति खलु। नाम उभयोः कश्चन तत्र नाम उभयोः अपि देशभेदकारणात् एकत्रैव प्राप्तेः अभावात् कश्चन कलहः एव नास्ति। कलहः एव नास्ति यदि तर्हि कथं बाधकभावः इति चेत् तदेव इदानीम् अग्रे स्पष्टीक्रियते। किं कथयति चेत् तत् पश्यन्तु। पुष्करसदः अपत्यम् इत्यर्थे बाह्वादित्वात् इञ, नाम बाह्वादिभ्यश्च इति एकं सूत्रमेव अग्रे अस्माभिः पठिष्यते। अत इञ तदनन्तरं बाह्वादिभ्यश्च इति सूत्रमेव अग्रे पठिष्यते। अतः बाह्वादिगणे अयं शब्दः पठितः। कः शब्दः? पुष्करसद्, दकारान्तः शब्दः पुष्करसद् इति। यद्यपि अस्माभिः अत्र प्रयोगः साधनीयः वर्तते, पौष्करसादिः इति प्रयोगः साधनीयः वर्तते। अतः आदौ तस्य प्रयोगस्य रूपसिद्धिः भविष्यति, ततः परं वयं सिद्धान्ते प्रवेक्ष्यामः। तदेव कथयन्नस्ति, तदेव च कुर्वन्नस्ति व्याख्याता अपि। पुष्करसदः अपत्यम् इत्यर्थे बाह्वादित्वात् इञ, नाम बाह्वादिगणः एकः वर्तते, अग्रे अस्माभिः पठिष्यते। तत्र पुष्करसद् इति दकारान्तः शब्दः अपि पठितः वर्तते। तर्हि पुष्करसदः अपत्यम् इत्यर्थे बाह्वादित्वात् इञ, नाम बाह्वादिगणपठितत्वात् अत्र इञ इति प्रत्ययः भवति। का स्थितिः? पुष्करसद् इञ। अपि च अत्र इदमपि अवधानं कर्तव्यं। पुष्करसद् इति द्वयोः पदयोः समासेन सिद्धं वर्तते, अथवा द्वयोः पृथक् पृथक् शब्दयोः समासेन सिद्धं वर्तते। अत्र पूर्वपदं भवति पुष्कर, उत्तरपदं भवति सद् इति। समीचीनं। समस्तपदम् इदं वर्तते। समीचीनम्। अतः पुष्करसद् इञ इत्यवस्थायाम् अग्रे कथयति अनुशतिकादीनां च इति यत् सूत्रं वर्तते, तेन सूत्रेण उभयोः पदयोः आदिवृद्धिः, नाम द्वौ पदौ अस्मिन् समस्तपदे स्तः, अथवा द्वाभ्यां पदाभ्याम् अस्य समस्तपदस्य निर्माणं जातं वर्तते इति उक्तं किल। अतः पुष्करसद् नाम अत्र एकं सूत्रं वर्तते अनुशतिकादीनां च, नाम तत्र वृद्धिविषयकम् एव तत्सूत्रं वर्तते। तत्सूत्रमपि अग्रे आयास्यति, वयं पठिष्यामः। तेन उभयपदवृद्धिः क्रियते। नाम पूर्वपदं यद् वर्तते तस्य आदेः अचः वृद्धिः भवति, उत्तरपदं यद् वर्तते तस्य अपि आदेः अचः वृद्धिः भवति। एवं रीत्या पदद्वयस्य लाभश्च अस्माकं तत्र समासे भवति इति अपि वयं जानीमः। अतः प्रकृते पुष्करसद् इत्यत्र पदद्वयं यद् वर्तते, पुष्कर इति एकं पदं, सद् इति च पदान्तरं यद् वर्तते, तयोः आदिवृद्धिः भवति। पुष्कर इत्यत्र विद्यमानः यः उकारः तस्य औ इति जायते,
अपि च सद् इत्यत्र विद्यमानः यः आद्यः अच अकारः सकारोत्तरवर्ती अकारः तस्यापि वृद्धिः जायते। अतः पौष्करसाद इ इति तत्र भवति। पौष्करसादि इति शब्दात् तत्र सुप्रत्ययः सस्यरूपविसर्गे सति पौष्करसादिः इति रूपं तत्र सिद्धं भवति। एवं किल इति तु रूपसिद्धिः अस्माभिः कृता। परन्तु अस्माभिः कः विचारः आरब्धः? अस्माभिः विचारः आरब्धः वर्तते औपगवम् इत्यादिषु, अथवा पूर्वं मध्ये इतोपि प्रयोगाः दत्ताः आसन्, त्वाष्ट्रः इत्यादिषु अथवा मघवतः इत्यादिषु अन्त्यवृद्धिः अथवा उपधावृद्धिः या वर्तते ताम् अन्त्यवृद्धिम् अथवा वृद्धिं प्रबाध्य तत्र आदिवृद्धिः प्रवर्तेत इति। तस्याः विषये इदानीम् अग्रे अस्माभिः चर्चा करिष्यते। अग्रे कथयति, पश्यन्तु। पौष्करसादिः इत्यस्य रूपसिद्धिः अस्माकं बुद्धौ अस्ति एव, वयं सा रूपसिद्धिः श्रुता एव, दृष्टा एव। इदानीम् अग्रे पश्यन्तु किं कथयति। पुष्करसदशब्दस्य अनुशतिकादौ, नाम अनुशतिकादिगणः यः कृतः वर्तते, अनुशतिकादिगणः किं निमित्तः कृतः वर्तते? उभयपदवृद्धिविधानार्थः कृतः वर्तते। यतः अनुशतिकादिनां च इत्यनेन उभयपदवृद्धिः क्रियते इत्यतः। समीचीनं। तर्हि किमुक्तं? पुष्करशब्दस्य अनुशतिकादौ पाठात्। अस्तु, एतत्तु अस्य उभयपदवृद्धिविषये एव उक्तं। नाम पुष्करसदविषये उभयपदवृद्धिः जायते, नाम तत् पाठात् अत्र उभयपदवृद्धिः भवति। अग्रे कथयति, तत् पश्यन्तु। तत्र यदि आदिवृद्धिः अन्त्योपधः वृद्धिः न बाधेत। समीचीनं। नाम आदिवृद्धिः का? तद्धितेष्वचामादे अथवा किति च इत्यपि। अन्त्योपतः वृद्धिः न बाधेत, द्विवचनम् अस्ति। अर्थात् अन्त्यवृद्धिः या वर्तते अर्थात् अचोण्यणिति, उपधा वृद्धिश्च या वर्तते अर्थात् तत्र अत उपधायाः अनयोः यदि वृद्धिं न कुर्यात्, का वृद्धिः? आदिवृद्धिः। तदा आदिवृद्ध्या उपधावृद्ध्या च, समीचीनं, पौष्करसादेः सिद्धत्वात्। एवं खलु? आदिवृद्ध्या नाम तद्धितेष्वचामादेः, यतः कः प्रत्ययः वर्तते? इञ, सः ङित् वर्तते। अतः आदिवृद्ध्या पुष्करसद् इत्यस्मिन् शब्दे पूर्वपदं यद् वर्तते पुष्कर, तस्य उकारस्य वृद्धिः भवति। एवं खलु? औ इति आयाति। उपधा वृद्धिः च या वर्तते का? अस्माकं अत उपधायाः, तेन सद् इत्यत्र विद्यमानस्य उपधाभूतस्य अकारस्य वृद्धिः भविष्यति। एवं खलु? अतः पौष्करसाद इ पौष्करसादिः इति प्रयोगः आभ्यां द्वाभ्यां वृद्धिसूत्राभ्यामपि सिद्ध्यति खलु? अतः उपधावृद्ध्या च पौष्करसादेः सिद्धत्वात् अनुशतिकादौ, अनुशतिकादिगणः यः कृतः तत्र पुष्करशब्दः पठितः उभयवृद्धिविधानार्थम्। अनुशतिकादौ पुष्करसच्छब्दपाठः अनर्थकः स्यात्। नाम पुष्करसद् शब्दः यः अनुशतिकादिगणे पठितः सः तस्य तत्र पाठः एव व्यर्थः खलु स्यात्। किं प्रयोजनं? यतोहि तत्र तद्धितेष्वचामादेः अनुशतिकादीनां सूत्रद्वयस्य अपि प्रवृत्त्या पौष्करसादिः इति प्रयोगे वृद्धिः सिद्ध्यत्येव खलु। अतः किमर्थं तत्र अस्य सूत्रस्य नाम अनुशतिकादिगणे किमर्थं पुष्करसत् शब्दः पठनीयः? तत्र पाठः अनर्थकः खलु। समीचीनम्। अतः किं कथयति, किम् अत्र ज्ञातव्यं? पुष्करसत्पाठस्य, पुष्करसच्छब्दस्य, नाम पुष्करसद् इति यः शब्दः वर्तते तस्य शब्दस्य अनुशतिकादिगणे पाठः यः कृतः सः पाठः अत्र ज्ञापयति यत् आदिवृद्धिः उपधावृद्धिम् अथवा
अन्त्यवृद्धिं प्रबाध्य प्रवर्तते इति। सः शब्दः एव तत्र ज्ञापकभूतः भवति। अन्यथा पुष्करसद्शब्दः तत्र यः पठितः उभयवृद्धिविधानार्थं सः व्यर्थः खलु। तर्हि एतावता किम् आयातम्? एतावता इदमायातं यत् सत्यपि देशभेदे कयोः देशभेदः? आदिवृद्धेः अन्त्यवृद्धेश्च, अपि च आदिवृद्धेः उपधावृद्धेश्च। अनयोः द्वयोः सत्यपि देशभेदे सति सत्यपि देशभेदे तत्र आदिवृद्धिः या भवति सा अन्त्यवृद्धिम् उपधावृद्धिं च प्रबाध्य एव प्रवर्तते इत्यर्थः। समीचीनम् इति एतावान् विषयः अत्र स्पष्टः भवति। अतः व्याख्यायाः अग्रिमायाः पङ्क्तेः पूर्वमहं प्राक्तनीं स्पष्टताम् अत्र कर्तुम् इच्छामि। अतः उपगु अण इत्यवस्थायां तत्र अन्त्यवृद्धिः भवति, अथवा तत्र गुणानन्तरं पुनः तत्र उपधावृद्धिः भवितुम् अर्हति इति तु न शङ्कनीयम्। अथवा त्वाष्ट्रः इति प्रयोगः त्वष्ट्र अण् इत्यवस्थायाम्, अथवा तत्र मघवत् अण् माघवतः इत्यत्र वा मघवत् अण् इत्यवस्थायां वा उपधावृद्धिः या वर्तते सा उपधावृद्धिः सा त्वाष्ट्रः इत्यत्र अन्त्यवृद्धिः, माघवतः इत्यत्र च उपधावृद्धिः न प्रवर्तते इति तत्र कश्चन सिद्धान्तः अस्माभिः दृढः स्थापनीयः। समीचीनम्। अतः वयं रक्षिताः भवामः। औपगावः इति प्रयोगः न भवति, परन्तु औपगवः अथवा औपगवम् इत्यादयः एव तत्र प्रयोगाः भवन्ति इति सिद्धान्तः बुद्धौ स्थापनीयः। समीचीनम्। इदानीम् एतादृशसिद्धान्तकथने तत्र किञ्चित् भाष्यस्य अपि न्यायं पुरस्कृत्य व्याख्याता अत्र चर्चां कुर्वन्नस्ति। वयं तन्न्यायम् अपि आदाय किञ्चिदिव अत्र चर्चां करिष्यामः। किं कथयति पश्यन्तु अग्रे। अतस्तक्रकौण्डिन्यन्यायात् सत्यपि सम्भवे बाधनं भवति इति विज्ञायते इति भाष्ये स्पष्टम् इति। आदौ पङ्क्तेः सामान्यम् अर्थं कथयामि, तदनन्तरम् अत्र यः न्यायः उक्तः वर्तते सः न्यायः कः, तन्न्यायविषये भाष्ये च किम् उक्तं वर्तते तद्विषये वयं चर्चां करिष्यामः। कथञ्च अत्र प्रकृतप्रसङ्गे तस्य न्यायस्य सङ्गतिः भवति इति वयम् अत्र चर्चां करिष्यामः। किं कथयति? अतस्तक्रकौण्डिन्यन्यायात् एकः न्यायः। तक्रं कौण्डिन्याय ब्राह्मणेभ्यः दधिदीयतां तक्रं कौण्डिन्याय। ब्राह्मणाः सन्ति, भोजनाय उपविष्टाः, तेषु कश्चन कौण्डिन्योऽपि वर्तते। नाम कौण्डिन्यगोत्रोद्भवः अथवा कौण्डिन्याख्यः कश्चन ऋषिविशेषः अपि वर्तते, अथवा ब्राह्मणविशेषोऽपि वर्तते। तस्य कृते तक्रं दातव्यम्। अन्ये तु ये सन्ति ब्राह्मणाः तेभ्यः दधि दातव्यं, कौण्डिन्याय तु तक्रमेव दातव्यम् इति कश्चन न्यायः। परन्तु सः न्यायः कथं प्रकृते सङ्गच्छते इति एतदर्थम् अपि च इतोपि तस्य तेन न्यायेन किं विवक्ष्यते इति एतदर्थम् अस्माभिः भाष्यस्थलं यदि किञ्चित् अवलोक्यते तर्हि अस्माकम् इतोपि स्पष्टता भवति। एतन्न्यायविषये तत्र भाष्यकारेण विशेषेण विन्मतोर्लुक् इति किञ्चन सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य तत्र 63अधिकशततमं सूत्रं भवति। 64163 तन्न अपरं सूत्रम्। षष्ठाध्यायस्य चतुर्थपादस्य 63अधिकशततमं सूत्रं भवति प्रकृत्यैकाच् इति। प्रकृत्यैकाच् इति सूत्रे भाष्यकारेण किमुक्तम् एतन्न्यायविषये तद् एकवारं पश्यामः।
तत्र उच्यते सत्यपि सम्भवे बाधनं भवति तद्यथा ब्राह्मणेभ्यो दधिदीयताम् तक्रं कौण्डिन्याय इति सत्यपि सम्भवे दधिदानस्य तक्रदानं निवर्तकं भवति इति नाम दधिदानस्य सत्यपि सम्भवे तक्रदानं यद् वर्तते तत् तक्रदानं दधिदानस्य निवर्तकं भवति इति। पश्यन्तु, दधि अपि अस्ति, तक्रमपि अस्ति, समीचीनं। ये सर्वेपि अन्ये ब्राह्मणाः सन्ति तेभ्यस्तु सर्वेभ्यः दधि प्रदत्तं, परन्तु कौण्डिन्याय दधि न दातव्यं, तस्मै तक्रमेव दातव्यम्। एवं खलु? यद्यपि दधि तस्मै अपि दातुं शक्यते, परन्तु केनचन कारणेन तस्मै दधि न दातव्यं, तस्मै तु तक्रमेव दातव्यं। तत्र कारणं किमपि भवितुमर्हति, आरोग्यगतं कारणं वा अथवा विधानगतं कारणं वा अथवा सः स्वयमेव न इच्छति वा अथवा विशेषेण तस्य कृते तक्रमेव दातव्यम् इति केनचन कारणेन कश्चन केनचन निर्दिष्टं स्यात् वा, समीचीनम्। अतः सत्यपि सम्भवे, नाम दधि तस्मै दातुं शक्यते, क्लेशो नास्ति, तक्रदानं निवर्तकं भवति, नाम तस्य दधिदानस्य तक्रदानं निवर्तकं भवति, नाम तक्रदानं यद् वर्तते तत् दधिदानस्य निवृत्तिं करोति इत्यर्थः। अग्रे कथयति भाष्यकारः, एवं यः अपि सत्यपि सम्भवे विन्मतोर्लुक् टिलोपं बाधिष्यते इति, नाम तत्र कस्मिंश्चित् प्रसङ्गे उक्तं वर्तते, नाम टिलोपस्य बाधं विन्मतोर्लुक् इति करिष्यति इति। तत्रत्यः प्रसङ्गः, नाम विन्मतोर्लुक् इत्यनेन टिलोपः कस्मिन् उदाहरणे विवक्षितः वर्तते तत् इतोपि तत्र विस्तरेण द्रष्टुं शक्यते। प्रकृते आगच्छामः। प्रकृते अन्त्यवृद्धिः या वर्तते, उपधावृद्धिश्च या वर्तते, तयोः सत्यपि सम्भवे, नाम तयोः प्रवृत्तेः सत्यपि सम्भवे प्रकृते आदिवृद्धिः या वर्तते सा आदिवृद्धिः निवर्तका भवति, तयोः निवृत्तिं करोति इत्यर्थः। निवर्तिका भवति, तयोः निवृत्तिं करोति इत्यर्थः। नाम यद्यपि भवितुम् अर्हति, तर्हि अत्र प्रकृते वयं दधिदानत्वेन अन्त्यवृद्धिम् अथवा उपधावृद्धिं स्वीकुर्मः। तक्रदानं यद् वर्तते तत् तक्रदानत्वेन अत्र आदिवृद्धिं स्वीकुर्मः। अतः तदेव यथा भाष्यकारेण उक्तं, सत्यपि सम्भवे दधिदानस्य तक्रदानं निवर्तकं भवति। कस्मिन् प्रसङ्गे? ब्राह्मणेभ्यो दधिदीयतां तक्रं कौण्डिन्याय इत्यस्मिन् प्रसङ्गे। अतः प्रकृते अपि अन्त्यवृद्धिः उपधावृद्धिः अनयोः उभयोः वृद्ध्योः सत्यपि सम्भवे तत्र आदिवृद्धिः या भवति सा आदिवृद्धिः बाधिका भवति, प्रबाध्य प्रवर्तते इति तक्रकौण्डिन्यन्यायात् अपि तत्र प्रकृते इत्थं प्रतिपादितं। किञ्च पुष्करसद्, वस्तुतः अयं न्यायः तदेव पुष्करसद् शब्दस्य यः पाठः कृतः वर्तते क्व अनुशतिकादिगणे, तन्न्यायस्य एव पोषकः नैव, तत्र शब्दपाठद्वारा यः सिद्धान्तः अस्माकं पुरतः आयाति तस्य सिद्धान्तस्य एव पोषकः अयं न्यायः तक्रकौण्डिन्यन्यायः इति काचित् चर्चा अस्मिन् एतन्न्यायविषये अपि व्याख्यात्रा अत्र कृता। यद्यपि एतेन न्यायेन अस्माभिः यत् साधनीयं वर्तते तत्तु व्याख्यात्रा पूर्वं साधितमेव वर्तते, अथवा अस्माभिः पूर्वं ज्ञातमेव वर्तते। नाम पुष्करसत् शब्दः तत्र पठ्यते, तत्र पाठसामर्थ्यात् अस्माभिः ज्ञायते यत् आदिवृद्धिः या वर्तते सा आदिवृद्धिः अन्त्यवृद्धेः उपधावृद्धेश्च बाधिका भवति इति। समीचीनम् इति कश्चन विषयः अत्र अस्माभिः स्फुटीकृतः। समीचीनम्। अतः तद्धितेषु अग्रे अपि सर्वत्रापि यत्र आदिवृद्धिः जायते तत्रैव अन्त्यवृद्धेः अथवा उपधावृद्धेरपि
देशभेदे सत्यपि अथवा देशभेदे अपि यदि तत्र वृद्धिविधानं प्राप्यमाणं वर्तते तर्हि तस्य बाधः एव अस्माभिः आदिवृद्ध्या अवगन्तव्यः इति बुद्धौ स्थापनीयम्। समीचीनम्। इदानीम् अग्रे किमुच्यते, अग्रे कः विचारः अत्र उच्यमानः वर्तते, सः विचारः अपि सिद्धान्तपरकः अस्माभिः अत्र अस्ति द्रष्टव्यः। अग्रे श्लोकवार्तिकं वर्तते, समीचीनम्, अनुष्टुप्-वृत्तेन उपनिबद्धं वर्तते। तेन श्लोकवार्तिकेन विशिष्य तस्यापत्यम् इत्यस्य अर्थस्य काचित् विशिष्टा व्यवस्था, विशिष्टः सिद्धान्तः अस्माभिः ज्ञातव्यः वर्तते। श्लोकवार्तिकम् इत्थं भवति: तस्येदमित्यपत्येऽपि बाधनार्थं कृतं भवेत्, उत्सर्गशेष एवासौ वृद्धान्यस्य प्रयोजनम्। पुनः पठामि: तस्येदमित्यपत्येऽपि बाधनार्थं कृतं भवेत्, उत्सर्गशेष एवासौ वृद्धान्यस्य प्रयोजनम्। समीचीनम्। श्लोकवार्तिकं वर्तते। अत्र अस्माभिः श्लोकत्वेन अपि वार्तिकानि पठ्यन्ते इति भवन्तः जानन्ति। तत्र धिगुपर्यादिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्यते। उपसर्वतथोः कार्य धिगुपर्यादिषु त्रिषु इत्यादि कारकप्रकरणे अपि एकं श्लोकवार्तिकम् अस्माभिः पठितमासीत्, भवन्तः स्मरेयुः। तादृशम् एव श्लोकवार्तिकम् अत्रापि अस्माभिः पठ्यमानं वर्तते। समीचीनम्। अस्तु, तर्हि किं कथयितुम् इच्छति एतेन श्लोकवार्तिकेन? तत्र कथयति व्याख्याता: तस्येदमित्यपत्येऽपि इत्यादि इदं श्लोकवार्तिकं वर्तते। आं, भाष्ये अपि एवमेव इदं वार्तिकं पठितं वा, अथवा भाष्ये तदेव वार्तिकस्वरूपं यथा भवति, नाम यथा अन्यानि वचनानि यथा भवन्ति तद्वद् पृथक् वचनद्वयं पठितं तस्य श्लोकत्वेन निर्माणं दीक्षितेन कृतं वा अथवा काशिकादिषु पूर्वं कृतं वा इति एतदर्थं तु ते ग्रन्थाः द्रष्टव्याः। यदि वयं कोष्ठकगतां सङ्ख्यां पश्यामः, वार्तिकसङ्ख्या या प्रदत्ता वर्तते, तर्हि कोष्ठके सङ्ख्याद्वयं प्रदत्तं वर्तते। अतः सङ्ख्याद्वयस्य प्रदानेन तत्र कदाचित् सामान्यवचनत्वेन, नाम अश्लोकत्वेनापि अस्य पाठः भवितुम् अर्हति। तदर्थं भाष्यं द्रष्टव्यं भवतु। अस्माकं तु प्रकृते वार्तिकस्य अस्य अवगमनस्य अस्ति उद्देश्यं। तत्र कथयति व्याख्याता, किं कथयति? तत्र प्रथमचरणस्यायमर्थः, नाम प्रथमचरणं यद्वर्तते तस्य एषः अर्थः वर्तते। सः अर्थः इदानीम् अग्रे ज्ञातव्यः वर्तते। कथयति: तस्येदम् इति विहितः अण। समीचीनं। तस्येदम् इति कस्मिंश्चित् अर्थे अण विधीयते। क्व सः अर्थः उक्तः वर्तते? तदर्थम् अष्टाध्याय्याः परिचयः अस्माकं नितान्तम् अपेक्षितः। इति चेत् चतुर्थाध्यायः वर्तते, तृतीयः पादः वर्तते, 20-तमं च सूत्रं वर्तते। किं? तस्येदं 43120। समीचीनं। तस्येदम् इति विहितः अण प्रथमचरणं खलु। प्रथमचरणः कियान् वर्तते? तस्येदमित्यपत्येऽपि इति एतस्य अर्थः उच्यमानः वर्तते। बाधनार्थं कृतं भवेत् इत्यस्य विषये तु अग्रे अस्माभिः पठिष्यते, परन्तु तस्येदमित्यपत्येऽपि इत्येतावतः भागस्य तत्र अर्थः अस्माभिः अधुना ज्ञायमानः वर्तते। तर्हि तस्येदम् इत्यनेन सूत्रेण विहितः यः अण
कथयति अग्रे अपत्ये अर्थे अपि भवति एवं खलु कुतः कथयति इदमर्थे तस्याप्यन्तरभावात् इति एवं वा न वा नाम इदम् इत्यस्मिन् अर्थे तस्यापि अन्तर्भावः भवति तस्य नाम कस्य अपत्यम् इत्यस्य नाम तस्य इदं किम् इदं नाम अपत्यम् अपत्यमपि तस्य भवितुम् अर्हत्येव किल वा न वा तस्य अपत्यमपि भवितुम् अर्हत्येव तस्य इदं नाम किमपि युतकं कङ्कतं सङ्गणकम् एतादृशानि वस्तूनि यानि इदं पदवाच्यानि भवितुम् अर्हन्ति अथवा इदं शब्दवाच्यानि भवितुम् अर्हन्ति तद्वत् तत्र अपत्यमपि इदं शब्देन अस्माभिः अवगन्तुं शक्यते खलु अथवा तस्य बोधः भवत्येव खलु अतः नाम तस्येदम् इत्यनेन यः विहितः अणसः अपत्यार्थे अपि भवितुम् अर्हति इति तत्र कारणमिदमेव दीयते इदम् इत्यनेन अपत्यम् इत्यस्यापि ग्रहणं भवत्येव अतः कथयति अग्रे तेन किं तेन अग्रे कथयति अतः तस्यापत्यम् इत्यणविधानं व्यर्थम् इति आक्षेपः भोः तस्यापत्यम् इत्यनेन यः अण विधीयते सः अण व्यर्थः वर्तते एवं खलु कुतः का अपेक्षा यतः तस्येदम् इत्यनेन एव सिद्ध्यति खलु अपि च तस्यापत्यं कुत्र अस्ति तस्यापत्यं चतुर्थपादस्य चतुर्थाध्यायस्य प्रथमपादस्य 92तमं सूत्रं वर्तते तस्यापत्यमिति प्रथमे पादे पठितं चतुर्थाध्यायस्य तस्येदम् इति तु तृतीये पादे पठितं वर्तते इति स्पष्टता कर्तव्या स्थानं भवेत् अन्यथा स्थानज्ञानं भवेत् सूत्राणां क्व किं किं सूत्रं वर्तते ततः पूर्णतया सिद्धान्तः बुद्धौ प्रविष्टः भवति अस्तु किं कथयति अतः तस्यापत्यम् इति अणविधानं व्यर्थमित्याक्षेपः इति आक्षेप्ता यः वर्तते सः इत्थम् आक्षिपन् वर्तते कुतः का अपेक्षा तस्येदमित्यनेन एव सिद्ध्यति समीचीनम् अग्रे कथयति न च अत इय इति सूत्रं किं वर्तते चतुर्थाध्यायस्य प्रथमपादस्य 95तमं सूत्रं वर्तते 92तमं सूत्रं किं वर्तते तस्यापत्यम् अत इय किं वर्तते कथितं सूत्रं वर्तते 95तमं सूत्रं वर्तते समीचीनम् अतः अत्र स्वपोषणाय स्वतर्कस्य पोषणाय अथवा स्वकीयं यद् अभिमतं प्रदत्तं वर्तते केन पूर्वपक्षिणा अथवा आक्षेपस्य कर्त्रा तस्य तर्कस्य पोषणाय इतोपि यत्किमपि उच्यमानं वर्तते तेन तदपि न शङ्कनीयं तद् उच्यमानमस्ति इदानीम् अग्रे तथापि न कथनीयं किं न कथनीयं तद् अत इञ इत्यतः आरभ्यते न कथनीयम् इत्यस्य तु निषेधः न च इत्यतः कृतः एव समीचीनं किं कथयति न च अत इञ इत्याद्युत्तरसूत्रार्थं नाम तत्र प्रथमे पादे अत इञ इत्यादीनि विधानानि कृतानि वर्तन्ते नाम अदन्तात् इञ इति प्रत्ययः भवति अतः तस्यापत्यम् इत्यतः अनन्तरं यानि सूत्राणि वर्तन्ते अत इञ इत्यादीनि इत्यादि आदिग्रहणं कृतम् इत्याद्युत्तरसूत्रार्थं तस्यापत्यम् इत्यावश्यकम् इति वाच्यम् नाम तदर्थं तत्र तस्यापत्यम् इत्यस्य अपेक्षा वर्तते अदन्तेभ्यः प्रातिपदिकेभ्यः इञ इति प्रत्ययः कर्तव्यः वर्तते अतः तस्यापत्यम् इति सूत्रं कर्तव्यम् इति न वक्तव्यं तर्हि तत्र इति कः नाम इति पूर्वपक्षी इति आक्षेपस्य कर्ता एव कथयन् अस्ति तर्हि कथयति अग्रे एवं हि सति तस्यापत्यम् अत इञ इत्येकमेव सूत्रम् अस्तु
खलु। यदि अत इय इत्यस्य कृते तस्यापत्यम् इत्यस्य अर्थस्य अपेक्षा अस्ति तर्हि किमर्थं तस्यापत्यम् इति पूर्वं पृथक्तया सूत्रं पठ्यते? तस्यापत्यमत इय इति एकमेव सूत्रं क्रियताम् वा न वा? एकमेव सूत्रम् अस्तु। कथयति अग्रे, तथा च तस्यापत्यम् इति पृथक् सूत्रकरणं व्यर्थम् इति आक्षेपः पर्यवस्यति इति। नाम आहत्य पूर्वपक्षी अत्र इदमेव कथयन् अस्ति। वस्तुतः इदं समग्रं वाक्यमेव पूर्वपक्षिणः अथवा आक्षेपस्य कर्तुः एव वर्तते इदं वाक्यं। तस्य कस्यचित् विषयस्य निषेधः अत्र उत्तरपक्षिणा न क्रियमाणः वर्तते, परन्तु समग्रं वाक्यमेव सः एव पूर्वपक्षिणः कृते वदन्नस्ति। नाम एवं तत्र उत्तरसूत्रार्थम् इदं सूत्रमपेक्षितं, यदि एतत् समाधानं भवता उच्यते तर्हि तन्न कुतः न इति चेत् तस्यापत्यं तत्र तस्यापत्यम् अति इति एकमेव सूत्रं खलु कर्तुं शक्यते। अतः तस्यापत्यम् इति पृथक् सूत्रमेव न कर्तव्यम्। अस्तु, यदि भवान् मम वचनम् इदं नाङ्गीकरोति, नाम तस्येदम् इत्यनेन एव तस्यापत्यम् इत्यपि इत्यस्यापि गतार्थता भवति इति यदि, तर्हि तु तत्र सूत्रं व्यर्थं भवति इति यदि भवान् तत्र मम विषयं नाङ्गीकरोति, तर्हि तत्र यदि भवान् कथयति अत इय इत्यस्य सूत्रस्य कृते तस्यापत्यमिति सूत्रं कर्तव्यं, तत्र नाम तस्मिन् अर्थे अदन्तात् इय प्रत्ययः कर्तव्यः, तर्हि तदर्थमपि पृथक्तया तत् सूत्रं लेखनीयमिति नास्ति खलु। एकमेव सूत्रं करोतु समग्रं, किं तस्यापत्यमत इय इत्येव सूत्रं करोतु। पृथक्तया एतत् सूत्रं न कर्तव्यमेव इति आक्षेपः। अस्तु, यदि तस्येदं भवान् तृतीये पादे पश्यति, चतुर्थाध्यायस्य तृतीये पादे तस्येदमिति सूत्रं पश्यति, अत इय इत्यादीनि विधानानि प्रथमे पादे आचार्येण उक्तानि, तत्र तस्यापत्यम् इत्यर्थः अपेक्षितः, तर्हि अस्तु, अपेक्षितः यदि तर्हि अपि पृथक्तया सूत्रस्य पठनस्य अपेक्षा एव नास्ति। भवान् तस्यापत्यमत इय इति पार्थक्येन तत्र एकमेव सूत्रं रचनीयं, पृथक्तया सूत्रं न कर्तव्यम् इति आक्षेपः पर्यवस्यति। नाम एषः आक्षेपः अत्र उपस्थितः भवति इति उच्यते। इति एतावता तु पूर्वपक्षः स्थापितः। अपि च तस्यापत्यमित्यपत्येऽपि क्षन्तव्यः, मूले यदुक्तं तस्येदमित्यपत्येऽपि इति च यदुक्तं तद् एतावतः श्लोकस्य एतावतः चरणस्य प्रथमस्य चरणस्य अयम् अर्थः प्रकृते उक्तः। समीचीनम्। अत्र समाधत्ते, अस्य समाधानम् इदानीं द्वितीयेन पादेन क्रियते। तत्र द्वितीयेन चरणेन क्रियते। किम् उच्यते? बाधनार्थं कृतं भवेत् इति। समीचीनम्। अतः इदानीम् अस्माभिः आक्षेपः सम्यक्तया आदौ बुद्धौ धारणीयः, अवगन्तव्यः। तदनन्तरं तस्य अत्र एतेन समाधानम् अस्माभिः प्राप्तं भवति। समीचीनम्। बाधनार्थं कृतं भवेत्। इदानीम् इदं यत् समाधानं मूले उक्तं वर्तते, अस्य समाधानस्य अत्र स्पष्टता इदानीम् अस्माभिः करिष्यते। किं कथयति अग्रे? तस्येदम् इत्यणं बाधित्वा, समीचीनं, वृद्धाच्छः इति छः अपत्ये प्राप्तः वा न वा? तस्येदम् इत्यनेन अण् क्रियते, सत्यम् अङ्गीकुर्मः। तत्र इदम् इत्यनेन शब्देन अपत्यम् इत्यपि अर्थः जायते, सत्यं। परन्तु तस्येदम् इत्यस्य अपवादः कश्चन वर्तते, अथवा बाधकः कश्चन वर्तते। कः? वृद्धाच्छः। वृद्धाच्छः इति कुत्र वर्तते इति चेत् चतुर्थाध्यायस्य द्वितीयपादस्य 14% सूत्रं वर्तते। किं? वृद्धाच्छः इति। समीचीनं। तर्हि तस्येदम् इत्यस्य बाधः क्रियते केन? छप् प्रत्ययेन। तत्र बाधकञ्च यद् वर्तते, नाम कथं बाधः करोति इति चेत्
कथं बाधं करोति इति चेत् येन नाप्राप्ति न्यायेन, तस्य अपवादः खलु एषः, अतः एव बाधः भवति। समीचीनं। यद्यपि तस्येदम् इति अग्रे वर्तते, क्व तृतीये पादे वर्तते चतुर्थाध्यायस्य, वृद्धाच्छः तु द्वितीये पादे वर्तते चतुर्थाध्यायस्य, तथापि अपवादः तु क्वापि भवितुम् अर्हति, पूर्वं वा परं वा। यथा ङिच्चालोन्त्यस्य इत्यादिषु आदेः परस्य अनेकाल्शित् सर्वस्य इत्यादिषु अस्माभिः पूर्वं पठ्यते एव, अथवा तत्र तत्र अस्माकम् अपवादविषये स्पष्टता अस्त्येव। अतः तस्येदम् इति इत्यनेन यः अण् विधीयते तम् अणं प्रबाध्य वृद्धाच्छः इत्यनेन सूत्रेण यदि क्वचित् तादृशः शब्दः दृष्टः, यः शब्दः वृद्धसंज्ञकः भवति, वृद्धसंज्ञकश्च कः भवति, वृद्धिर्यस्याचामादिस्तद्वृद्धं। समीचीनं। तादृशमपि उदाहरणमग्रे चर्चयिष्यते, सद्यः सिद्धान्तः श्रोतव्यः। अतः वृद्धाच्छः इति छः अपत्ये प्राप्तः, एवं खलु। यदि तस्येदम् इत्यनेन इदम् इत्यनेन अपत्यस्यापि ग्रहणं भवति, अतः अपि च तस्येदम् इत्यनेन एव निर्वाहः तत्र कर्तव्यः, तर्हि तत्र तस्येदम् इत्यनेन विधीयते यः अण्, तम् अणं प्रबाध्य अपत्यार्थे वृद्धाच्छः इत्यनेन सूत्रेण छप् प्रत्ययः प्राप्तः भवति, एवं खलु। तर्हि तत्र भानोः अपत्यं भानवः इति प्रयोगः न स्यात्, परन्तु भान्वीयः इति अनिष्टः प्रयोगः स्यात्। तद्विषये अपि मूले एव चर्चा अग्रे करिष्यते। अस्तु, कुतः? यतः भानुशब्दः यः वर्तते सः वृद्धसंज्ञकः वर्तते, यतः तस्य आद्यः अच् यः वर्तते सः वृद्धिवर्णः वर्तते, अतः वृद्धिर्यस्याचामादिस्तद्वृद्धम् इत्यनेन तस्य वृद्धसंज्ञा अपि स्यात् इति। समीचीनं। तदेव अग्रे कथयति। तस्येदम् इति अणं बाधित्वा वृद्धाच्छः इति छः अपत्ये प्राप्तः। समीचीनं। सः तु नापेक्षितः, अपत्ये छप् प्रत्ययः नापेक्षितः इति आदौ एव चिन्तयन्तु। अग्रे कथयति। तद्बाधनार्थं तस्यापत्यम् इति पृथक् सूत्रं कृतमित्यर्थः। मूले यदुक्तं किं बाधनार्थं कृतं भवेत् इत्यस्य अयमर्थः अस्ति इत्यर्थः, एवं किल। अतः तस्यापत्यम् इत्यस्य सूत्रस्य भोः प्रयोजनम् अस्त्येव। तस्येदम् इत्यनेन यद्यपि निर्वाहः कर्तुं शक्यते, अङ्गीक्रियते, परन्तु तस्येदम् इत्यस्य तु अपवादः छप् प्रत्ययः वर्तते। यत्र यत्र तस्येदम् इत्यनेन इत्यस्य अणः प्रवृत्तिः भवति, तत्र तत्र तम् अणं प्रबाध्य छप् प्रत्ययः अपि प्रवर्तते एव। यदि तस्य छप् प्रत्ययस्य अवकाशः वर्तते, वृद्धसंज्ञा यदि क्वापि वर्तते, तर्हि वृद्धसंज्ञकः कश्चन शब्दः क्वापि दृश्यते यदि, तर्हि। परन्तु अपत्यार्थे तु छप् प्रत्ययः सूत्रान्नापेक्षितः, अतः अपत्यार्थे प्राप्तस्य छप् प्रत्ययस्यापि बाधः भवतु, तदर्थं तस्यापत्यम् इति सूत्रं पृथक्तया अपेक्षितम्। समीचीनम्। अतः तस्य अपेक्षा अस्ति एव। समीचीनम्। इति श्लोकस्य प्रथमपङ्क्तेः अथवा प्रथमचरणद्वयस्य अर्थः अस्माभिः कृतः। अधुना द्वितीया पङ्क्तिः वर्तते, उत्सर्गः शेष एवासौ वृद्धान्यस्य प्रयोजनम् इत्यस्यापि पङ्क्तेः अर्थः अस्माभिः ज्ञातव्यः वर्तते, सिद्धान्ते च प्रवेष्टव्यं वर्तते। समीचीनं। किं कथयति? परन्तु अस्याः अपि पङ्क्तेः अवगमनात् पूर्वं कश्चन पूर्वपक्षः अत्रापि अस्माभिः वर्तते, चिन्तनीयः। कथयति अग्रे। नाम पूर्वपक्षः नाम अवतरणिका काचिदत्र बुद्धौ उपस्थापनीया वर्तते। तदर्थम् अग्रे किं कथयति तत् पश्यन्तु। ननु वृद्धाच्छः इति सूत्रं शेषाधिकारस्थं। समीचीनं। तद्धितेषु शेषाधिकारः अपि उक्तः वर्तते। समीचीनं। सः च शेषः, शेषाधिकारः क्व केन वा सूत्रेण उक्तः वर्तते इत्यत्र अपि अस्माकं किञ्चित् तत्र बुद्धिः भवेत्। अष्टाध्यायी पुरतः अस्माकम् अस्ति एव, तत्र एकं सूत्रं किं शेषे। समीचीनं।
चतुर्थाध्यायः वर्तते, द्वितीयः पादः वर्तते, 92तमं सूत्रं वर्तते। किं? शेषे। समीचीनं। सामान्येन वयं शेषस्य लक्षणं जानीमः। उक्तात् अन्यः शेषः, नाम यः विषयः उक्तः तस्मात् यः अन्यः अवशिष्टः वा सः शेषः भवति। तर्हि प्रकृते शेषे इति यत्र अधिकारः उच्यते, यतः शेषस्य अधिकारः उच्यते, ततः पूर्वं के अर्थाः उक्ताः भवन्ति तद् ज्ञातव्यं। तद् कथयति, व्याख्याता एव कथयति। पुनः पङ्क्तिं व्याख्यातुः पङ्क्तिं प्रति आयान्तु। ननु वृद्धाच्छः इति सूत्रं शेषाधिकारस्थम् अपत्यादिचतुरर्थ्यन्तेभ्यः अन्यः शेषः। एवं खलु? वृद्धाच्छः इति यत् सूत्रमस्ति तत् सूत्रम् आदौ कथयति, तत् सूत्रविषये आदौ व्याख्याता कथयति। नाम इदं सूत्रं शेषाधिकारस्थं वर्तते। शेषाधिकारः च कुतः आरब्धः इति मया उक्तम् एव। वृद्धाच्छः इति परिशीलयन्तु। वृद्धाच्छः इत्यस्य का सूत्रसङ्ख्या वर्तते? 14,100 इति सूत्रं तद् वर्तते। शेषाधिकारः कुतः आरब्धः? तस्मिन्नेव पादे 92तमात् सूत्रात्। समीचीनम्। अतः वृद्धाच्छः इति यः अधिकारः सः शेषाधिकारे अन्तर्भवत्येव। अतः तत्र उक्तात् अन्यः शेषः वर्तते। कः विषयः उक्तः वर्तते इति चेत् इतः पूर्वं के अर्थाः उक्ताः वर्तन्ते इति चेत् अपत्यार्थः। यदि वयं तद्धितप्रकरणारम्भात् शेषे इति सूत्राच्च पूर्वम् अर्थान् पश्यामः तर्हि तत्र एते अर्थाः उक्ताः भवन्ति। के? अपत्यार्थः तत्र उक्तः, अपि च निवासार्थः, देशार्थः, निवासार्थः, निर्वृत्तार्थः, अदूरभवः इति च अर्थः। एते चत्वारः अपि विशिष्टाः अर्थाः अस्माभिः अग्रे पठिष्यन्ते। अपत्यार्थे तु वयं स्मः एव। समीचीनं। तदर्थं पृथक् पृथक् सूत्रमपि अग्रे पठिष्यते। समीचीनं। तर्हि तत् कथयन्नस्ति। किं कथयन्नस्ति पश्यन्तु। अपत्यादिचतुर्थ्यन्तेभ्यः, अपत्यादिचतुरर्थ्यन्तेभ्यः, अपत्यार्थः अपि तत्र वर्तते, अपि च चतुरर्थाः, ते चत्वारः अर्थाः के? एते एव। के? देशार्थः, निवासार्थः, निर्वृत्तार्थः, अदूरभवश्च। चातुरर्थिकप्रकरणमेव अग्रे अस्माभिः पठिष्यते। तस्मिन् चातुरर्थिकप्रकरणे एते चत्वारः अर्थाः प्राधान्येन अन्तर्भवन्ति। के? देशार्थः, निवासार्थः, निर्वृत्तार्थः, अदूरभवः इति च अर्थः। तत्र ते चत्वारः अर्थाः तत्र पठिष्यन्ते। ते चत्वारः अर्थाः। ततः अपि पूर्वं पठितः अपत्यार्थः। एते पञ्च अर्थाः वस्तुतः शेषे इति अधिकारारम्भात् पूर्वं पठिताः भवन्ति। क्व? तद्धितेषु। समीचीनम्। अतः तत्र किं कथयन्नस्ति? तत्र कथयन्नस्ति यद्भोः वृद्धाच्छः इति यत् सूत्रं वर्तते तत्तु शेषाधिकारे अन्तर्भवति खलु। शेषाधिकारात् पूर्वं, नाम शेषः कः? नाम अपत्यादिचतुरर्थन्तेभ्यः यः अन्यः वर्तते सः खलु शेषः। अर्थात् अपत्यार्थस्य अन्तर्भावः शेषेण भवति, देशार्थस्य अन्तर्भावः शेषेण भवति, निवासार्थस्य अन्तर्भावः शेषेण भवति, निर्वृत्तार्थस्य अन्तर्भावः शेषेण भवति, अदूरभवश्च इति अदूरभवार्थस्य अन्तर्भावः शेषेण भवति। एतेषां पञ्चानामपि अन्तर्भावः शेषेण भवति। अतः एव उक्तात् अन्यः खलु शेषः। एवं वा न वा? तत्र अपत्यार्थोपि उक्तः एव अस्ति। अतः अपत्यार्थात् भिन्नार्थे छप्रत्ययः वृद्धाच्छः इत्यनेन भवति। अपत्यार्थे तु तस्य प्राप्तिरेव नास्ति। एवं खलु? इति तदेव पूर्वपक्षी एव पुनः आक्षिपन्नस्ति अधुना। एवं खलु? अतः तदेव अग्रे कथयति। तथा च अपत्यार्थस्य शेषाधिकारस्थत्वाभावात्,
अपत्यार्थः यः वर्तते सः तु शेषाधिकारे नान्तर्भवत्येव। शेषे इत्यतः पूर्वमेव अपत्याधिकारः चर्चितः भवति। उक्ताच्च अन्यः यः भवति सः शेषः भवति। अपत्यार्थः तत्र उक्तः, अतः तस्मात् भिन्नार्थः एव तथा अग्रे गृहीष्यते। तस्मिंश्च शेषाधिकारे वृद्धाच्छः इत्यपि सूत्रं वर्तते। समीचीनं। तदेव कथयति। तथा च अपत्यार्थस्य शेषाधिकारस्थत्वाभावात्, नाम अपत्यार्थः शेषाधिकारे नान्तर्भवति इति कृत्वा तस्मात् तत्र छप्रत्ययस्य अप्रसक्तेः, तत्र नाम क्व अपत्यार्थे गम्यमाने छप्रत्ययस्य अप्रसक्तेः, नाम छप्रत्ययस्य तत्र प्रसक्तिरेव न भवति, प्रवृत्तिरेव न भवति। तद्बाधनार्थत्वं, कस्य बाधनार्थत्वं? छप्रत्ययस्य बाधनार्थत्वं तस्यापत्यम् इत्यस्य कथम् इत्यत आह, नाम तस्यापत्यम् इत्यस्य सूत्रस्य छप्रत्ययबाधनार्थत्वं कथं भवति भोः इति तत्र अवतरणिकारूपेण कश्चन पूर्वपक्षः अत्र उपस्थाप्यते वा न वा? अवगम्यते किल? पुनः सरलैः वचोभिः वदामि। छप्रत्ययः शेषाधिकारे उक्तः, शेषश्च उक्तात् अन्यः एव भवति। कः विषयः एतावता तद्धितेषु उक्तः भवति? अपत्यार्थः पुनश्च चत्वारः अर्थाः देशादयः ये परिगणिताः। तेभ्यः यः भिन्नार्थः, एवं खलु, सः एव तत्र शेषशब्देन शेषपदार्थेन अस्माभिः ग्राह्यः, यथा एतावता अस्माभिः पूर्वं प्राक्तनप्रकरणेषु सर्वत्र दृष्टमेव। अतः उक्तात् अन्यार्थः, अपत्यार्थः अपि तत्र उक्तः वर्तते, अतः अपत्यार्थस्तु शेषाधिकारे नान्तर्भवति। अयञ्च छः अथवा इदं वृद्धाच्छः इति यत् सूत्रं तत् शेषाधिकारे एव अन्तर्भवति। अतः शेषाधिकारे अपत्यार्थः एव नान्तर्भवति। तर्हि अपत्यार्थः एव नान्तर्भवति, तर्हि अपत्यार्थे छप्रत्ययस्यापि विधानं न भवति खलु, यतः सः तु शेषाधिकारे पठितः। छप्रत्ययस्य विधानं यदि अपत्यार्थे न भवति तर्हि तस्यापत्यम् इति छप्रत्ययस्य बाधनाय कर्तव्यं पृथक् सूत्रम् इति कथं? न खलु सम्भवति, इति अपेक्षा एव नास्ति खलु। यतः अपत्यार्थे छप्रत्ययस्य प्राप्तिः यदि भवति तदैव खलु तत्र अस्माभिः तत्र तस्यापत्यम् इत्यस्य बाधकत्वं वक्तुं शक्यते छप्रत्ययस्य। छप्रत्ययः अपत्यार्थे एव न प्राप्तः भवति, अथवा अपत्यार्थः शेषे एव नान्तर्भवति। अतः कथं छप्रत्ययस्य बाधनाय तस्यापत्यम् इति सूत्रम् अत्र अपेक्षितम् इति उच्यते इति पूर्वपक्षिणा पुनः कश्चन पक्षः उपस्थापितः। एवं खलु। यद्यपि सिद्धान्तः स एव अस्माभिः ज्ञास्यते। कः? नाम छप्रत्ययस्य बाधनाय एव तत्र तस्यापत्यमिति सूत्रम् अपेक्षितम् इत्येव यद्यपि सिद्धान्तः, परन्तु या समस्या अथवा यः पक्षः पुरतः इदानीम् उपस्थापितः वर्तते तस्य पक्षस्य इदानीम् अग्रे समाधानं करिष्यते। तस्य समाधानं च विधाय अस्माकं पुनः एषा स्पष्टता दृढः भविष्यति। सत्यं यत् शेषे इत्यस्मिन् अधिकारे तत्र अपत्यार्थः नान्तर्भवति, अतः छप्रत्ययस्य तत्र प्रवृत्तिः न जायते, एवं खलु। तथापि तत्र कश्चन सिद्धान्तः इतोपि ज्ञातव्यः वर्तते, श्रोतव्यः वर्तते। तस्य सिद्धान्तस्य श्रवणानन्तरम् अस्माकं स्पष्टता भविष्यति यत् नैव तस्यापत्यं, नाम यः अपत्यार्थः वर्तते सः अपत्यार्थः शेषाधिकारे अपि क्वचिद् अन्तर्भवति। कथं भवति? तदेव वैचित्र्यम् अस्माभिः इदानीम् अग्रे द्रष्टव्यं वर्तते। परन्तु एतावान् विषयः, एतावती अवतरणिका अथवा एतावान् यः पूर्वपक्षः उपस्थापितः वर्तते
तस्य स्पष्टता नितान्तम् अपेक्षिता अस्ति। समीचीनं भवतु। एवं तर्हि अग्रे अत्र किं कर्तव्यमस्ति इति चेत् तदेव उत्सर्गः शेषः एवासु वृद्धान्यस्य प्रयोजनम् इति या अपरा पङ्क्तिः पठिता वर्तते, तस्याः पङ्क्तेः पठनात् अत्र स्पष्टता भविष्यति यत् अपत्यार्थः कथं शेषाधिकारे अपि क्वचित् अन्तर्भवति इति। तदर्थं व्याख्या अनुसर्तव्या। तर्हि एवं पृष्ट्वा नाम छप्रत्ययस्य अप्रसक्तेः तद्बाधनार्थत्वं तस्यापत्यम् इत्यस्य कथम् इत्यत आह इति पृष्ट्वा कथयति आह अर्थात् कथयति। किं कथयति? उत्सर्गः शेष एवासौ इति। इदानीं तृतीयः चरणः यद्वर्तते श्लोकस्य तस्य इदानीम् अस्माभिः समन्वयनं कर्तव्यम्। उत्सर्गः शेषः एवासौ किं कथयति अग्रे तत् पश्यन्तु। आदौ उत्सर्गः नाम कः तद्विषये कथयति। उत्सृज्यन्ते अदन्तबाह्वादिप्रकृतिभ्यः वियुज्यते। उत्सृज्यते इति एकवचने एव अस्ति। अस्तु, उत्सृज्यते अदन्तबाह्वादिप्रकृतिभ्यः वियुज्यते इति उत्सर्गः। उत्सर्गः नाम कः? इदानीं तृतीयं चरणं यद् वयं पठन्तः स्मः, उत्सर्गः शेष एव असौ, तत्र उत्सर्ग इति शब्दः यः प्रयुक्तः तस्य शब्दस्य यदि अर्थः ज्ञातव्यः, तस्य चरणस्य यदि अर्थः ज्ञातव्यः, तर्हि तत्र उत्सर्गशब्दः यः प्रयुक्तः तस्य अर्थः खलु अस्माभिः ज्ञातव्यः। अतः तत् उत्सर्गशब्दस्य निर्वचनं कुर्वन् अस्ति व्याख्याता। किम्? उत्सृज्यते प्रकृते वस्तुतः उत्सृज्यते इत्यस्य कः अर्थः? वियुज्यते। इतोपि स्पष्टीकुर्वन् अग्रे इतोपि कथयिष्यति। सद्यः व्युत्पत्तिः श्रोतव्या। उत्सृज्यते अर्थात् वियुज्यते। केभ्यः वियुज्यते? तत्पङ्क्तौ एवं कथयति, अदन्तबाह्वादिप्रकृतिभ्यः वियुज्यते। यत् अथवा यः सः उत्सर्गः। एवं खलु? तत्र अदन्त इत्यनेन किम् अवगन्तव्यम्? अत्र अदन्तबाह्वादिप्रकृतिभ्यः इत्युक्तं खलु। तत्र अदन्त इत्यनेन किम् अवगन्तव्यम्? अदन्त इत्यनेन तत्र अत इति अवगन्तव्यं। समीचीनं। बाह्वादिप्रकृतयः के अत्र अवगन्तव्याः? बाह्वादिभ्यश्च इति अग्रे सूत्रम् आगमिष्यति। तेन इय इति प्रत्ययः विधीयते। बाह्वादिगणे पठिताः ये शब्दाः वर्तन्ते तेभ्यः विधीयते। समीचीनम्। अतः अदन्त बाह्वादिप्रकृतिभ्यः नाम वस्तुतः तु अर्थः कः? नाम अकारः यासां प्रकृतीनाम् अन्ते ताः प्रकृतयः अदन्तप्रकृतयः। नाम सम्बन्धः क्व वर्तते? अत इय इत्यत्र वर्तते। बाह्वादिप्रकृतयः इति उक्तं खलु। नाम बाह्वादिगणे पठिताः ये शब्दाः वर्तन्ते, यः गणः अग्रे पठिष्यते अस्माभिः, ते शब्दाः प्रकृते बाह्वादिप्रकृतिभ्यः बाह्वादिप्रकृति इत्यनेन शब्देन ग्राह्याः। समीचीनम्। अतः कथयति, किं कथयति? उत्सृज्यते अर्थात् अदन्तबाह्वादिप्रकृतिभ्यः वियुज्यते इत्युत्सर्गः। समीचीनं। कथयति अग्रे, कर्मणि घञ् नाम अत्र उद् इति उपसर्गपूर्वकात् सृज् इति धातोः तत्र कर्मार्थे घञ् प्रत्ययः विधीयते। समीचीनम्। अतः उत् सृज् घञः अवशिष्यते अ इति। सृज् इत्यत्र लघुपदगुणः भवति, ऋ इत्यस्य स्थाने अर् इति गुणः भवति। उद् सर्ज् अ जकारस्य कुत्वं चोकुघृण्यतोः उत् सर्ग उद् सर्ग अ। उद् इत्यत्र दकारस्य चर्त्वेन तकारः लभ्यते, उत् सर्ग इति लभ्यते। समीचीनम्। अतः प्रकृते उत्सर्गशब्दः एवं सिद्ध्यति, तस्य निर्वचनम् एवं भवति, तस्य अर्थः च इत्थं वर्तते। समीचीनम्। अग्रे इतोपि अस्याः पङ्क्तेः स्पष्टीकरणं कुर्वन् अग्रे कथयिष्यति। अपि च अस्माकं
अस्माभिः यः पक्षः एतावता उत्थापितः वर्तते तस्य पक्षस्य च विषये स्पष्टीकरणम् अग्रे करिष्यति। वयं पूर्वपक्षम् एतावता यं श्रुतवन्तः तं पूर्वपक्षं बुद्धौ स्थापयेम, अग्रे तस्य समाधानाय च अग्रिमपाठाय सिद्धाः भवेम। एतावता अद्यतनपाठे तु अत्र तृतीयचरणे यत् समाधानं वक्ष्यमाणं वर्तते तस्य पूर्वपक्षत्वेन एव अथवा अवतरणिकात्वेन एव अस्माभिः अत्र श्रवणं कृतम्, अपि च प्रथमः द्वितीयः च चरणः तु पठितः एव। एते सिद्धान्तः नितान्तं ज्ञातव्याः, यतः अग्रे एतेषां महती अपेक्षा वर्तते। एकवारं ज्ञाताः यदि, तर्हि अग्रे सुतराम् अस्माकं शास्त्रे तद्धितशास्त्रे अग्रे प्रवेशाय क्लेशः एव न भविष्यति। भवतु, अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अपत्याधिकारप्रकरणस्य 7मः एषः पाठः सम्पन्नतां गतः।